नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी भूतपूर्व गृहमंत्री कांग्रेस नेता च शिवराज पाटिल महोदयः दिवंगतः वरिष्ठः कांग्रेस नेता तथा भूतपूर्व केंद्र गृहमंत्री श्री शिवराज पाटिल महोदयः शुक्रवासरे प्रभाते लातूरस्थे स्वभवने दिवंगतः। सः 91 वयस्कः आसीत्। इंदिरा गांधी, राजीव गांधी, मनमोहन सिंह इत्येतेषां मन्त्रिमण्डले राष्ट्ररक्षा, व्योमयानं, गृहम् इत्येताः सुप्रधानविभागाः महोदयेन अनेन ऊढाः। तथा च लोकसभाध्यक्षपदं च सः अलङ्चकार। अष्टोत्तर-द्विसहस्रतमे वर्षे यदा मुम्बै नगर्यां भीकराक्रमणं जातं तदा सः आसीत् गृहमन्त्री। अस्य हेतोः च सः तत्स्थानं तत्याज। आदराञ्जलयः। केरळराज्य परिवहनसङ्घस्य अथवा KSRTC संघस्य मूनार् बस् निस्थानकेन्द्रस्य राजदर्शन द्वितल बस्यानम् अतीतमासाभ्यन्तरे 1 कोटि रूप्यकात् परं सम्पाद्य इतिहासविजयम् अलभत। एकाद् बस् यानाद् एव ईदृश आयः अलभत इति आश्चर्यजनकं भवति। बस् याने प्रविश्य यात्रिकेभ्यः मूनार् देशस्य വശ്य सौन्दर्यं द्रष्टुं शक्यन्ते। मूनार् बस् निस्थानाद् आरभ्य कोच्चि धनुष्कोडी रथ्यामार्गेण देवीकुळम्, आनयिरङ्गल्, ग्याप् रोड् देशान् सन्दृश्य पुनः बस् निस्थाने समागच्छेत्। प्रभाते 9 मध्याह्ने 12:30 सायङ्काले 4 च समयक्रमः। बस् यानस्य प्रथमश्रेण्यां 11, द्वितीयश्रेण्यां 39 यात्रिकाः सञ्चरितुं शक्यन्ते। चिटकाः ऑनलाइन द्वारा अथवा बस् यानात् च गृहीतुं शक्यन्ते। धन्यवादः।